श्रीमन्नारायणीयम् दशकम् 16 नरनारायणयोः अवतारः दक्षयागः च। दक्षो विरिञ्चतनयोत्तमनोस्तनूजाम् लब्ध्वा प्रसूतिमिह षोडश चापकन्याः। धर्मे त्रयोदश ददौ पितृषु स्वदाम् च स्वाहाम् हविर्भुजि सतीम् गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तम् नारायणम् नरसकम् महितानुभावम्। यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रववृषोर्नुनुवुः सुरौगाः। दैत्यम् सहस्रकवचम् कवचैपरीतम् साहस्रवत्सरतपः समराभिलभ्यैः। पर्याय निर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मम् त्वम् भ्रातृमान् बदरिकाश्रममध्यवात्सीः। शक्रोत ते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतम् प्रजिगायमारम्। कामो वसन्तमलया नीलबन्धुशाली कान्ता कटाक्षविशिखैर्विकसद्विलासैः। विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वाम् भीतस्त्वयात्त जगदे मृदुहासबाजा। भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसत्विह जुषध्वमिति त्वम् विस्मयेन परितस्तुवतामतैषाम् प्रादर्शय स्वपरिचारककातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलै किल मोहमापुः। दत्तां त्वया च जगृहुस्त्रपयैव स्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम्। दृष्ट्वोर्वशीं तव कथां च निशम्य शक्रः पर्याकुलो जनिभवन् महिमाभमर्षात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव। दक्षस्तु धातुरतिलालनया रजोऽन्धो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्धस भवत्तनुमेव शर्वम् यज्ञे च वैरपिशुने स्वसुतां व्यमानीत्। क्रुद्धेशमर्दितमकः स तु कृत्तशीर्षः देवप्रसादितहरादतलब्धजीवः। त्वत्पूरितक्रतुवर पुनरापशान्तिम् सत्वं प्रशान्तिकर पाहि मरुत्पुरेश। नारायणाखिल गुरो भगवान् नमस्ते।